हरिः ॐ। श्रीकृष्णकमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकीनन्दनश्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकृत् षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सपादहरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इळापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तः सञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जागन्धानुलिप्ताङ्गो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुः भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः काळीयफणमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं कृष्णस्य देवस्य नाम्नामष्टोत्तरं शतम्। कृष्णेन कृष्णभक्तानां गीतं गीतामृतं पुरा। स्तोत्रं कृष्णप्रियतमं श्रुतं तस्मान्मया परम्। कृष्णनामामृतं नाम परमानन्दकारणम्। ईति बाधादिदुःखघ्नं परमायुष्यवर्धनम्। दानं व्रतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। जपतां शृण्वतामेतत् कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदम्। धनावहं दरिद्राणां जयेच्छूनां जयावहम्। शिशूनां गोकुलानां च पुष्टिदं पूर्णपुण्यदम्। बालरोगग्रहादीनां शमनं शान्तिमुक्तिदम्। समस्तकामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापत्रयापहम्। कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने। नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं जपन् देवि व्रजंस्तिष्ठन् दिवानिशि। सर्वग्रहानुग्रहभाक् सर्वप्रियतमो नरः। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान्। निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।